श्रीशनैश्वरस्तोत्रम् श्रीगणेशाय नमः अस्य श्रीशनेश्वरस्तोत्रस्य दशरथऋषीः शैनेश्वरो देवता तिष्ठुपछन्दः शैनेश्वरपित्यर्थे जपे विनियोगः दशरथवाच कोणान्तको रुद्रयमोऽत प्रभु कृष्णशनिः पिङ्गलमन्दसौरिः नित्यं समृतो यो हरति च पीडां तस्मै नमा श्रीरविनन्दनाय सुरासुरा किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरकन्नदाश्च विड्यन्ति सर्वे विषमस्थितेन तस्मै न मा श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्नाश्रये कीटपतङ्गभङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै न मा श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि अत्र सेनानिवेशः पुरपत्तनाति पिड्यन्ति सर्वे विषमस्थितेन तस्मै न मा श्रीरविनन्दनाय तिलैर्यवैर्माशगुणन्नदर्णे लोहेन नीलाम्बरदानतो वा प्रीणातमन्त्रेण दवासरे च तस्मै नमा रविनन्दनाय प्रयागकुले यमुनातटे च सरस्वतीपुण्यजले गृहायां यो योगिना ध्यानगतोऽपि सुस्म तस्मै न मा अन्यप्रदेशात् स्वगृहं प्रविष्टं स्तदीयवारे नराः सुखे स्या गृहाद्गतो यो न पुना प्रयाति तस्मै न मा श्रीरविनन्दनाय स्त्रष्टा सम्भोर्भुवनातरस्य जाता हरि संहरते पिनाकी एकस्त्रिधारुज्यजुषामुहूता तस्मै नमासी रविनन्दनाय शन्यष्टकं या प्रयता प्रभाते नित्यं सुपुत्रे पशुपान्धवैश्व पटेश्च सौख्यं भूयि भोगयुक्तम् प्राप्नोति निर्वाणपदं परं सः कोणस्तपिङ्गलो बभ्रा उष्णारौद्रान्तकोयमः शौरिः शनेश्चरो मन्दः पिम्पलादेन संस्तुताः एतानि दशनामानि प्रातरुत्थापया पठे शनेश्चरकृता पीडा न कदाचिद्भविष्यति श्री दशरथ प्रोक्त शैनेशोत्र संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद